वै वै पाकयज्ञः पाकयज्ञः सा पाकयज्ञः पाकयज्ञः सा यज्ञ इति पाकयज्ञः सैषा सा सैषा ैषान्तरा अन्तरा प्रयाजानो याजान् प्रयाजानु याजानन्तरान्तरा प्रयाजानो याजानो याजान यजमानस्य प्रयाजानो याजान् प्रयाजानो याजान यजमानस्य प्रयाजानो याजानिति प्रयाजा अनुयाजानस्य लोके लोके यजमानस्य लोके लोके वहिता वहिता लोके लोके वहिता तामवहिता वहिता अवहितेत्यवाहिता अभिमन्त्रयेत मन्त्रयेताभ्यभिमन्त्रयेत सुरूपवर्षवर्णे सुरूपवर्षवर्णे मन्त्रयेत मन्त्रयेत सुरूपवर्षवर्णे सुरूपवर्षवर्ण सुरूपवर्षवर्णे सुरूपवर्षवर्ण वर्षवर्ण इति सुरूपवर्षवर्णे पशवः पशव इति पशवः वै वै पशवः पशवो वै वायुडेडा वै वायुडा पशूनिडेडा पशोनेवैव पशोन् पशोनेव पै वै लोपः पयते पयतौपोपः पयते यज्ञं पयते यज्ञं वै वै यज्ञं वै देवा देवा वै वै देवा देवा अदुह्रन्नदुह्रन् देवा देवा अदुह्रन् यज्ञो दुःख्रन् यज्ञः यज्ञोऽसुरागो असुराणु यज्ञोऽसुरागो असुरागो अदुहत्ते ते दुहत दुहत्ते असुरास्ते ते सुरा असुरा यज्ञदुग्धा असुरा असुरा यज्ञदुग्धा परा परा यज्ञदुग्धा परा यज्ञदुग्धा इति यज्ञदुग्धा भवन् परा परा भवन् अभवन् यो भवन्न भवनुजः वै वै यो वै यज्ञस्य वै वै यज्ञस्य दोहं यज्ञस्य दोहम् दोहं विद्वान् दोहं विद्वान् यजते विद्वान् यजते यजतेऽप्यभियजते यजतेऽपि